श्री हनुमत स्तुतिः। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत्, तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत्, तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत्, तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत्, तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत्, तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत्, तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत्, तस्य सर्वभयं नास्ति,
रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः। रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवश्यदर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः। रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवश्यदर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः। रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवश्यदर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः। रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवश्यदर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः। रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवश्यदर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः। रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवश्यदर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजदारे गृहवरे च भयं नास्ति कदाचन। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः। रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः। उदधीकर्मणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवश्यदर्पः। एवं 12 नामानि कपीन्द्रियस्य महात्मनः। स्वापकाले प्रबोधे च
यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजदारे गृहवरे च भयं नास्ति कदाचन हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजदारे गृहवरे च भयं नास्ति कदाचन हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजदारे गृहवरे च भयं नास्ति कदाचन हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजदारे गृहवरे च भयं नास्ति कदाचन हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजदारे गृहवरे च भयं नास्ति कदाचन हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजदारे गृहवरे च भयं नास्ति कदाचन हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजदारे गृहवरे च भयं नास्ति कदाचन हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनशकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि
कपीन्द्रियस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजदारे गृहवरे च भयं नास्ति कदाचन। इति श्री हनुमत् स्तुतिः। श्री हनुमतार्पणमस्तु। ओम हनुमते नमः।